ओंकारो बिंदु संयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरु ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरन्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्तिः पूजामूलं गुरोर्पदं मन्त्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्ति द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम्। एकं नित्यं विमलमचलं सर्वधी साक्षीभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। मन्नाथ श्रीजगन्नाथ मद्गुरु श्रीजगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। जङ्दारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगीनां हंसतत्त्वं हरिहरणमिदं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपतिः परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलादिनाथम्। अथ श्रीमद्भागवत महापुराणं तृतीयस्कन्ध 32 धूममार्ग ओ अर्चिरादि मार्गरे जाउଥିବା जीवर गति और भक्ति योगर उत्कृष्टता वर्णना। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। निगमकल्पतरोर्गलितं फलं सुखमुखातमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुर्मुहुः रसिका भुवि भावुका। कपिल उवाच अथो जो गृहमेधियान् धर्मानेवावसन् गृहे कामम् अर्थं च धर्मान् तान् दुग्धीभूय विपर्तितान्। स चापि भगवद्धर्मात् काममूढपराङ्मुख जजते क्रतुभिर्देवान् पितृंश्च श्रद्धयान्वितः। तत्श्रद्धया क्रान्तमतिः पितृदेवव्रतः पुमान् गत्वा चान्द्रमसं लोकं सोमुपा पुनरेष्यति। यदा चाहीन्द्रसज्जायां शेतेन तासनो हरिः तथा लोकालयं जानति त्वएते गृहमेधिनां। ये स्वधर्मान् न दुह्यन्ति धीरा कामार्थहेतवे निस्सङ्गा न्यस्तकर्मणा प्रसन्ता शुद्धचेतसः। निवृत्ति धर्मनिरता निर्ममा निरहङ्कृता स्वधर्माख्येन सत्त्वेन परिशुद्धेन चेतसा। सूर्यद्वारेण ते जानति पुरुषं विश्वतो मुखं पदावरेशं प्रकृतिम् अस्योत्पत्त्यन्तभावनं। द्विपरार्धावसाने च प्रलयो ब्रह्मणस्तुते तावत् अध्यासते लोकं परस्य परचिन्तका। शम्भो नलानिलमिहन् मन्ममिन्द्रियार्थं भूतादिभिः परिवृतं प्रतिसन्निहिष्टु
अव्याकृतं विशति जर्हि गुणत्रयात्मा कालं पराख्यमनुभूय परः स्वयंभू ख्याम्भो नलालय वियन्मनो इन्द्रियार्थं भूतादिभिः परिवृतं प्रतिसन्ति हर्षु अव्याकृतं विशति जर्हि गुणत्रयात्मा कालं पराख्यमनुभूय परः स्वयंभू एवं परेत्य भगवन्तम् अनुप्रविष्टा ये योगिनो जितमो मरुन्मसो विरागा तेनैव साकममृतं पुरुषं पुराणं ब्रह्म प्रधानम् उपजन्तुम् अविगताभिमाना अथ तं सर्वभूतानाम् उत्पद्मेषु कृतालयम् श्रुतानुभावं शरणं व्रजभावेन भामिनी आद्य स्थिरचराणां जो वेदगर्भ सहर्षभिः योगस्वरैः कुमाराद्यैः सिद्धैर्योगप्रवर्तकैः भेददृष्ट्याभिमानेन निस्सङ्गेनापि कर्मणा कर्तृत्वात् सगुणं ब्रह्म पुरुषं पुरुषर्षभम् ससंस्कृत्य पुनः काले कालेनेश्वरमूर्तिना जाते गुणव्यतिकरे यथा पूर्वं प्रजायते ऐश्वर्यं पारमेष्ठ्यां च तेऽपि धर्मविनिर्मितं निसेव्य पुनरायान्ति गुणव्यतिकरे सति ये तुह्यासक्तमनसः कर्मसु श्रद्धयान्विता कुर्वन्त्य प्रतिषिद्धानि नित्यान्यपि च कृष्णसः रजसा कुण्ठमनसः कामात्मानो जितेन्द्रिया पितृं जजन्त्यनुदीनं गृहेष्वभिरताशया त्रैवर्गिकास्ते पुरुषा विमुखा हरिवेदस कथायां कथनीयोरुर्विक्रमस्य मधुद्विष नूनं दैवेन विहता ये चाच्युतकथा सुधां हित्वा शृण्वन्त सद्गाथा पुरुषमिव बिडभुजः दक्षिणेन पथार्जम्नः पितृलोकं व्रजन्ति ते प्रजामनो प्रजायन्ते श्मशानान्तक्रियाकृत ततस्ते क्षीणसुकृता पुनर्लोकमिमं सति पतन्ति विवसादैवै सद्यो विभ्रंसितोदया तस्मात् त्वं सर्वभावेन भजस्व परमेष्टिनं तद्गुणाश्रयया भक्त्या भजनीय पदाम्बुजम् वासुदेवे भगवती भक्तियोग प्रयोजित जनयत्यासु वैराग्यं ज्ञानं यत् ब्रह्मदर्शनम् जदास्य चित्तमर्थेषु समेष्वीन्द्रियवृत्तिभिः न विगृह्णाति वैषम्यं प्रियम् अप्रियमित्युत स तदैवात्मनामात्मनं निस्सङ्गं सवदर्शनं हेयोपादेयरहितम् आरूढं पदमेत्यते ज्ञानमात्रं परं ब्रह्म परमात्मेश्वरः पुमान् दृश्यादिभिः पृथग्भावैर्भगवानेकयीयते एतावानेव योगेन समग्रेणेह योगिनः युज्यतेऽभिमतो ह्यर्थो यदसङ्गस्तु कृष्णसः ज्ञानमेकं पराचीनैरिन्द्रियैर्ब्रह्मनिर्गुणम् अवभात्यर्थरूपेण भ्रान्त्या शब्दादिधर्मिणा यथा महानहं रूप स्त्रीवृत् पञ्चविधस्वराट् एकादशविधस्तस्य वपुरण्डं जगज्जतः एतद्वै श्रद्धया भक्त्या योगाभ्यासेन नित्यशः समाहितात्मनिस्सङ्गो विरक्त्या परिपश्यति इत्येतत्कथितं गुर्भिः ज्ञानं तत् ब्रह्मदर्शनं येनानुबुध्यते तत्त्वं प्रकृतेः पुरुषस्य च ज्ञानयोगस्तमनिष्ठो नैर्गुण्यो भक्तिलक्षण द्वयोरप्येक एवार्थो भगवत्
शब्दलक्षणम् यथेन्द्रियै पृथग्द्वारैरर्थो बहुगुणाश्रय एको नानेयते तद् भगवान् शास्त्रवर्त्मभिः क्रियया कृतभिर्दानैस्तपः स्वाध्यायमर्चनैः आत्मैरिन्द्रियजनेनापि सन्न्यासेन च कर्मणां योगेन विविधाङ्गेन भक्तियोगेन चैव हि धर्मेण भयचिह्नेन यः प्रवृत्तिनिवृत्तिमान् आत्मतत्त्वावबोधेन वैराग्येण दृढेन च इयते भगवानेभिः सगुणो निर्गुणः सदृक् प्रावोचं भक्तियोगस्य स्वरूपं ते चतुर्विधं कालस्य अव्यक्तगतोर्जन्तिर्धावति जन्तुषु जीवस्य संस्कृतिर्बर्हिर्विद्या कर्मनिर्मिता जासंग प्रविशन्नात्मा न वेद गतिमात्मनः नैतत्खलायोपदेशेन नाभिनीताय करिचित् न स्तब्धाय न भिन्नाय नैव धर्मध्वजाय च न लोलुपायोपदेशेन गृहारूढचेतसे न भक्ताय च मे जातु न मद्भक्तदिशामपि श्रद्धाधानाय भक्ताय विनीताय न सूयवे भूतेषु कृतमैत्राय शुश्रूषाभिरताय च बहिर्जात विरागाय शान्तचित्ताय दीयतां निर्मत्सराय सूचये यस्याहं प्रेयसां प्रियः ज इदं शृणुयादम्ब श्रद्धया पुरुषः सकृत् जो वा विदत्ते मच्चित्तः स ह्येति पदवीं च मे इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे काकेळेये द्वात्रिंशोऽध्यायः भीमस्यापि रणे भङ्गो मुनेऽपि मतिभ्रमं यदि शुद्धम् अशुद्धं वा मम दोषः न विद्यते श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।